గణేష్ నవరాత్రుల సందర్భంగా కొన్ని వెరైటీ వినాయకుడి విగ్రహాలు కనిపించాయి. ఆ వెరైటీ ఏంటంటే ఈ విగ్రహాలు కదులుతాయన్నమాట. ప్రకాశం జిల్లా కనిగిరి పట్టణంలోని బోయపాలెంలో ఈ కదిలే వినాయకుడిని తయారు చేశారు. గణేష్ విగ్రహానికి వెనుక వైపు సుదర్శన చక్రం తిరుగుతూ ఆకట్టుకుంటూ ఉండగా ఆశీస్సులు ఇస్తున్నట్లు వినాయకుడి చేయి కదులుతూ ఉంది. విగ్రహానికి కుడివైపేమో గుండెలను చీలుస్తూ సీతారాముల విగ్రహాలను చూపిస్తాడు హనుమంతుడు. ఈ శ్రీరాముడితో విగ్రహాలతో కూడిన గణేశుడు అందరినీ ఆకర్షిస్తూ ఉన్నాడు. మరి ఈ భారీ గణేశుడి విలువెంతనుకున్నారు? అక్షరాల 4 లక్షల రూపాయలు. 22 అడుగుల భారీ విగ్రహాన్ని ప్రతిష్ఠించారు. ఈ విగ్రహం అందరినీ ఆకట్టుకుంటుంది. अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गंधोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तां प्रभवे श्रीगंधं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पण पुष्पैः पूजयामि सुमुखनागविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौनुकुञ्ज हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वागणपति कुम्भं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय नमः चतुराय नमः इन्द्रश्रीवान् मानकराय सर्वसिद्धाय सर्वात्मनां सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदायकं वरदाय नमः शासनं किरणलम्बरं शुभकनं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावलोचनं बालामुचनं चन्द्रनं राणीन्द्राणि रञ्जने कौलसुमं सज्जनमिके इनदैदायनं दान्तनं श्रीधनाजनं सुदुरकुला वेद्रेण जटलेन कर्कलवासनं चन्द्रं सुसुवडमने सौम्यन भक्तं धीरणा ग्रहवै अब हम अर्धनाक्षमार्ग्यं समर्पयामि पादं समर्पयामि आज विनवाचनं शुद्ध कृष्णान् समर्पयामि वस्त्रे गुणताक्षतान् समर्पयामि यज्ञपवित्रते अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गन्धोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तां प्रभवे श्रीगन्धं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पयामि पुष्पैः पूजयामि सुमुखनागविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौनुकुञ्ज हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वागणपति कुम्भं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय चतुराय नमः इन्द्रश्रीवान् मानकराय सर्वसिद्धाय सर्वात्मनां सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदायकं वरदाय नमः शासनं किरणलम्बरं शुभकनं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावलोचनं बालामुचनं चन्द्रनं राणीन्द्राणि रञ्जने कौलसुमं सज्जनमिके इनदैदायनं दान्तनं श्रीधनाजनं सुदुरकुला वेद्रेण जटलेन कर्कलवासनं चन्द्रं सुसुवडमने सौम्यन भक्तं धीरणा ग्रहवैसनं सिद्धिदेयकं दुर्वाग्लिपने सुधाकरेण विधेयनोनागरये सूरकण्डेन परस्मैन सुरतण्डेन चिदमय विग्रहण समस्तदेवदाराय नमः मायिने नमः मुष्पाय नमः कृष्णाय नमः प्रसन्नात्मने नमः विघ्नेश्वर समयष्टोत्तरशतनामार्चनं समर्पं धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं